पितरश्चोपासते तया माम अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यंतं वंदे गुरु परंपरा। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सभापतयः उपस्थिता विद्वांसः अस्माकं गुरुपादाचार्य प्रमोदचंद्र मिश्र महोदयः अपि च विश्वनाथ महतो महोदयः केरलतः नारायण नामोदरी महोदयः सुब्रत सरकार महोदयः मित्र रायगंतः अत्र तु बहवः सन्ति इदानीं मंजू चान्य ठेमकर महोदय अगरतलातः आसाम प्रदेशतः सुधी मुंडा तपस्विनी पाणिग्राही प्रमुखाः सन्ति अस्माकं जीएम कलेजतः विवेकानंद अपि जीएम कलेजतः सर्वेभ्यः नमो नमः। अद्य अत्यंत आनंदस्य अयं विषयः यत् अस्माकं उत्कलीयाः मेहर वंशजाः पश्चिमोत्कलस्य रत्नभूताः कवयः जी गंगाधर मेहर महोदयाः भवन्ति तेषां नाम्नि यः महाविद्यालयः वर्तते यः विश्वविद्यालयः वर्तते तस्य विश्वविद्यालयस्य संस्कृतविभागीय मुखिया सुनेली देई महोदया संस्कृतस्य कृते दत्तप्राणः अद्य अस्माकं तु आलोचिकारूपेण अस्माभिः संयुक्ताः सन्ति। विषयस्तु भवति हरे कृष्ण मेहर विरचित काव्येषु गवेषणाधार गवेषणां कृत्वा ऐषमः एका छात्री एव विद्यावारिधि उपाधिं प्राप्तवती पुनश्च तेषाम् अनुवादकला तेषां गीतमयं रचनं तत्सर्वम् एव वर्तते यत्र तु गवेषकाः गवेषणं कर्तुं शक्नुवन्ति तत्र आलोचनां करिष्यन्ति सुनेली देई महोदयाः। अद्य तु अस्माकम् आचार्यः प्रमोद हरिकृष्ण शतपथी महोदयः कुत्र सभायां व्यस्ताः सन्ति इदानीं ते सन्ति अतः दुर्गा शरणरथ महोदयस्य मंगलाचरणानन्तरमेव तेषाम् आशीर्वादवाक्यं वयं तावत् पृष्ट्यामः तदनन्तरं प्रमोदचन्द्र मिश्र महोदयानाम् एव कवितामयी स्वागतिकां पृष्ट्यामः। दुर्गा शरण इदानीम् अनुक्तं प्रार्थ्यते यत् वैदिक मंगलम् उपस्थापयति। श्री गुरुभ्यो नमः हरिः ॐ। स्वस्ति न इन्द्रो वृद्धशिरो वा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु प्रसादस्वावृतः कृष्णी मातरः सुभैया वा नो विदधे सुजग्मो यः अग्निजिह्वामनावस्तीर्ण चक्षसा विश्वे नो देवा अवसागो मह्निः भद्रं कर्णेऽभिशृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तष्टवाग्नोऽसस्तनोभिर्व्यावशेम देवहीतं यदायुः शतमिन्नो शरदो अन्ती देवा यत्रा नश्चक्राजरशन्तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिषतायुर्गन्तोः अदीतर्द्यौरदीतिरन्तरिक्षमदीतर्मा स पिता सपुत्रः विश्वे देवा अदितिः पञ्च जना अदितर्जातमदितर्जने त्वां हरिः ॐ। धन्यवादाः दुर्गासनरथ महोदयः। अहं तु इदानीम् अस्माकं ये अध्यक्षाः सन्ति भारतायनं विश्वायनं प्रमुख महाकाव्यानां कर्तारः संस्कृतस्य वरिष्ठाः मार्गदर्शकाः ऐषमः भवन्तः जानन्ति
यत् आचार्याणाम् अध्यक्षेणैव उत्तर संस्कृतकवितां प्रति उत्तर आधुनिकसंस्कृतकवितां प्रति स्वतन्त्रतया एव सम्माननम् आचार्याणाम् अध्यक्षेण प्रदत्तं साहित्येकारिं पक्षतः अस्माकं तु प्रियाः ज्येष्ठभ्रातरः उपदेष्टारः आचार्य अरुणरञ्जनमिश्रमहोदयः एव साहित्येकारिं पुरस्कारेण सम्मानितोऽपि सन्ति। तत्र आचार्याणां प्रचोदना एव मूलकारणमिति नास्ति तत्र सन्देहस्य अवसरः। अस्तु, इदानीमहं सम्प्रार्थे आचार्य हरिकृष्णसप्तमहोदयः एव आशीर्वचसास्मान् उत्साहयन्तु, तथा प्रमोदचन्द्रमिश्रमहोदयानामेव स्वागतिकं सूचयामः। धन्यवादाः बुद्धेश्वर षडङ्गी महोदयाः, सर्वेभ्यः नमस्काराः, सर्वेभ्यः नमो नमः। भवद्भिः वयं सर्वे स्मारिताः यत् शान्तिनिकेतन विश्वभारती विश्वविद्यालयस्य आचार्यः अरुणरञ्जनमिश्रमहोदयाः ऐषमः मर्यादाजनक साहित्य अकाडेमी पुरस्कारम् एव प्राप्तवन्तः। उद्घोषणं जातं, ते तु प्राप्स्यन्ति। तस्य पुस्तकस्य काव्यस्य नाम भवति शून्ये मेघगानम् इति, यथा बुद्धेश्वरेण उक्तं यत् उत्तर आधुनिककवितायाः परिभाषा भवति शून्ये मेघगानम्। तत्र शब्दसंयोजना, रचना शैली तथा अर्थगाम्भीर्यम् एतत् सर्वं जया रीत्या वर्णितं, तदेव पाठकानां सहृदयानां कृते अतीव आनन्ददायकं भवति। संस्कृतसाहित्यरचनाधारायाम् अहं तु कथयिष्यामि एका नवीना दिशा अरुणरञ्जनमहोदयेन प्रतिपादिता। अच्छा, तस्या दिशायाः अहं तु कथयिष्यामि। उत्कलप्रदेशे मूलभित्तिः ततः पूर्वमेव स्थापिता, किन्तु यथा अरुणरञ्जनेन काव्यप्रणयनं कृतं तथा तु इतः पूर्वं न जातम्। अद्य अस्माकं जे वन्दनीयाः कवयः, अतः तां धाराम् आधारीकृत्य वा हरेकृष्णमेहरमहोदयानां रचनाः आधारीकृत्य या गवेषणाधारा प्रचलिता विद्यते तद्विषये अद्य आलोचनं क्रियते। प्रायशः मासचतुष्टयात् प्रागेव तत्र हरेकृष्णमेहरविरचित तपस्विनी काव्यस्य वा गङ्गाधरमेहरविरचित तपस्विनी काव्यस्य मेहरमहोदयेन यः अनुवादः कृतः, तदुपरि केनचित् शोधप्रबन्धः प्रस्तुतः सेन्ट्रल् संस्कृत यूनिवर्सिटि पक्षतः, पुनश्च तिरुपति संस्कृत विश्वविद्यालय पक्षतः डाक्टर् सत्यनारायण आचार्य महोदयानां मार्गदर्शनेन शोधप्रबन्धद्वयं मया निरीक्षितम्। उभाभ्यामपि छात्राभ्यां सर्वविधदृष्ट्या तत्र काव्यानाम् आलोचनं कृतं, गवेषणाधारा कथं प्रचलिता अस्ति तद्विषये ताभ्यां सम्यक् सूचना अपि प्रदत्ता। अत्र आवश्यकता भवति यत् हरेकृष्णमेहरविरचितेषु काव्येषु किं तत्त्वम् आधुनिकं तत्त्वं तथा पुरातनतत्त्वम् उभयविधतत्त्वयोः कथं मिलनात्मकः सङ्गमः दृश्यते, तद्विषये पारम्परिकरीतिः आधुनिकी शैली उभयोः कथं समन्वयात्मकम् अत्र तथ्यम् उपलभ्यते, तद्विषये अस्माभिः अधिकतया अपि अनुसन्धानं कर्तव्यम्। एतदर्थम् अद्य ये इमं विषयम् आधारीकृत्य स्वकीयं भाषणं प्रदास्यन्ति ताः भवन्ति अस्माकं सर्वेषाम् आदरणीयाः कल्याणीयाः सुनेलिदेयी महोदयाः, गङ्गाधर
मेहर विश्वविद्यालय से ताहा एव विभागाध्यक्षाः भवन्ति बहु कार्यम ते कुर्वन्ति तथा गवेषणा प्रसंगे अध्ययन अध्यापन प्रसंगे पुनश्च हरे कृष्ण मेहर महोदयानां प्रसंगे अपि अतः ते तासाम अद्य यद् उपस्थापनम् तद् उपस्थापनम् अस्माकं सर्वेषां कृते एव उपादेयं लाभदायकं भविष्यति। संयुक्ताः विद्यन्ते उपस्थिताः सन्ति विद्यार्थिना अन्यत् एकं विषय तो भगवतां पुरस्तात् उपस्थापयितुम् इच्छामि यत् व्यासश्री परिवार पक्षतः इदं यत् आयोजनं क्रियते अनेन आयोजनेन बहवः एव उपकृताः भवन्ति युक्ताः सर्वेषाम् आशीर्वादः अस्माभिः प्राप्यते भगवतः जगन्नाथस्य आशीर्वादः अपि सर्वैः प्राप्यते। बहुनाम आधुनिकानां कविनां एकं काव्यं लिखितं तत्र उत्तर आधुनिक संस्कृत कविता शैल्याः भित्तिभूमि ही प्रतिष्ठापिता तथैव भवन्तः सर्वे अपि लिखन्तु अस्माकं साहित्य अकादमी पक्षतः केन्द्र साहित्य अकादमी पक्षतः बाल कवितायाः कृते अपि पुरस्कारः प्रदीयते और अस्माकं मूल पुरस्कारः मुख्य पुरस्कारः काव्यानां कृते प्रदीयते युव पुरस्कारः अपि प्रदीयते पुनः भाषा सम्मान पुरस्कारः अपि प्रदीयते। एतदर्थं भवन्तः सर्वे तया दिशा एव कार्यं कुर्वन्तु रचनां कुर्वन्तु तेन अस्माकम् उत्कल्याः बहवः कवयः तथा भारतवर्षस्य अपि बहवः कवयः एवं भूतान् पुरस्कारान् प्राप्तुं समर्थाः भविष्यन्ति सर्वेषाम् उपरि अस्माकम् आशीर्वादः विद्यते। केन्द्र साहित्य अकादमी पक्षतः संस्कृत प्रतिभायाः अपि प्रकाशनं भवति तत्र संस्कृत प्रतिभायां केवलं मौलिकलेखाः प्रकाश्यन्ते गद्यं पद्यं गल्पं नाटकं तथा संस्कृत भाषायां विरचितं गजलं एवं प्रकारेण भवन्तः सर्वे लिखन्तु जावत् पर्यन्तं मौलिकतायाः प्रकाशनं न भवति तावत् पर्यन्तं अस्माकम् अध्ययनम् अध्यापनम् अनुसंधानं सम्पूर्णं न भविष्यति। अतः सर्वेषाम् अन्तःकरणे संस्कृतज्ञानाम् अन्तःकरणे कापि मौलिकी चेतना विद्यते अस्माभिः यत् शास्त्रं पठितं तत् शास्त्रम् आधारीकृत्य अस्माकं चेतना तु रूपान्तरिता सञ्जाता तस्याः चेतनायाः परिप्रकाशनं भवेत् सा चेतना एव प्रतिभा सा चेतना एव नवनवोन्मेषशालिनी प्रज्ञात्मिका एव काचन असाधारणी सेमुषि अतः तस्याः प्रकाशनमाध्यमेन नूतनग्रन्थानां नूतनकाव्यानां नूतनकथानामपि रचना भवतु इति सर्वेभ्यः निवेदनं विनिवेद्य पुनरेकवारं अस्माकं सर्वेभ्यः वरिष्ठेभ्यः प्रणामं कृतज्ञतां च विनिवेद्य कनिष्ठेभ्यः तरुणेभ्यः एव मम शुभाकांक्षाः शुभाशीर्वादम् अन्ततो गत्वा अस्माकं प्रमोदचन्द्रमिश्रमहोदयेभ्यः प्रणामं विनिवेद्य विरमामि विस्तरात् धन्यवादाः। आचार्याणां चरणारविन्दे
नतितम समर्प्य तेषां यत् उद्बोधनं वस्तुतः बीजभूतम् उद्बोधनं यत्र तु नवीनानां रचनानां कृते अत्वभूतं भवति भवति सर्वैः एव प्राप्तं एवं कुर्वन्तु संस्कृत प्रतिभाया परिप्रकाशः भवति केन्द्र संस्कृत अकादमी पक्षतः तत्र भवतां मौलिक लेखाः अवश्यमेव प्रकाशिताः भविष्यति आचार्य अरुणनंदन मिश्र महोदयानां कृते अस्य अधिवेशनस्य सम्मानात्मकं समर्पणम् अस्माभिः क्रियते इदानीम् अहम् अनुरुन्धे आचार्य प्रमोद चंद्र मिश्र महोदय आचार्य प्रमोद चंद्र मिश्र महोदय तेषां काव्यमयीं स्वागतिकाम् उपस्थापयन्तु गुरुपादः प्रमोद चंद्र मिश्र वर्य चतुर्मुख मुखम्भोज वनहंस वधूर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती परम वंदनीयाः अध्यक्ष महोदयाः उपस्थिताः समग्र भारतवर्षस्य वंदनीयाः विद्वांसः तथा गवेषकाः छात्राश्च अस्माकं परमं सौभाग्यं यत् व्यासश्री नामकं अनुष्ठानं सम्प्रति राष्ट्रगौरवं प्रवर्धयति वयं जानीमः व्यासश्रीरित्यनुष्ठानं राष्ट्रगौरवबोधकं तत्र स्थित्वा हमात्मानं धन्यं मन्ये प्रतिक्षणं व्यासश्री नामकं यत् अनुष्ठानं राष्ट्रस्य गौरवं वर्धयति न तु केवलं एकस्य कस्यचित् अंशस्य प्रदेशस्य वा यतः वयं पश्यामः यदि कश्चित् हिन्दीं वदति सः एव उत्तरभारतीयः यदि कश्चित् उत्कलभाषां वदति सः उत्कलीयः वङ्गभाषां वदति वङ्गीयः परन्तु यदि कश्चित् संस्कृतं वदति सः समग्रराष्ट्रस्य गौरवोद्बोधकः महाशयः तादृशं संस्कृतस्य गौरव उद्बोधनार्थम् एवं भूतं यत् अनुष्ठानं प्रति रविवासरं नवीनं नवीनं विषयं आलोचयति न केवलं आलोचयति अपि तु नवीनान् गवेषकान् नवीनाः गवेषिकाः अपि अस्माकं पुरतः उपस्थापयति एवं भूतं यत् अनुष्ठानं व्यासश्रीरित्यनुष्ठानं राष्ट्रगौरवबोधकम् तत्र स्थित्वा हमात्वानं धन्यं मन्ये प्रतिक्षणं प्रतिक्षणं अहं आत्मानं धन्यं मन्ये यतः एवं भूते अनुष्ठाने स्थित्वा वयं तां देवभाषां विश्वभाषां श्रोतुं न केवलं पारयामः अपि तु तत्र स्थितानां रत्नानां यत् पर्यालोचनं तदपि ज्ञातुं शक्नुमः अस्तु नाम एवं भूतस्य अनुष्ठानप्रवरस्य जे अस्माकं अध्यक्षपादाः सन्ति इतः पूर्वम् अस्माभिः तेषां मधुमयं भाषणम् उद्बोधनं दिग्दर्शनञ्च अस्माभिः प्राप्तम् अतः तेषां कृते वयं स्वागतं सुस्वागतं व्याहरामः वाणी सुधा समाजे सां सततं मार्गदर्शिका सादरं स्वागतं तेषां श्रीहरे कृष्ण धीमताम् श्री हरे कृष्ण धीमताम वाणी सुधामयी अमृत तुल्यम वचनम जत श्रोतुम सर्वे प्रतीक्षन्ते प्रति रविवासरम कदा आचार्यः आगत्य अस्मान् उद्बोधयिष्यन्ति अस्माकं उपरि आशीर्वाद धारां प्रदास्यन्ति वाणी सुधामयी जेषां केवलं सुधामयी वाणी न अपि तु सततं मार्गदर्शिका वयं तेषां वाणीं श्रुत्वा मार्गदर्शनं प्राप्नुमः संस्कृतस्य कीदृशी प्रगतिः सम्प्रति जायते कथं केन्द्रपक्षतः संस्कृते विविधाः पुरस्काराः प्रदीयन्ते कीदृशं जूनां कृते तरुणानां कृते वयस्कानां कृते सर्वेषां कृते संस्कृतविषये कथं अनेके पुरस्काराः सन्ति तदर्थं यत्नः अस्माभिः कया दिशा विधातव्यः तदेव एते अस्माकं कृते
उद्बोधनं दत्तवन्तः मार्गदर्शनं अपि अकुर्वन् वयं जानीमः अद्य व्यासश्री पक्षतः शतकाव्य व्याख्यान मालायाः षष्ठीतमे व्याख्याने भवामः सप्तषष्ठीतमे व्याख्याने अस्मिन् व्याख्याने यद् वयं शृण्मः प्रति रविवासरं एवं व्याख्यानं प्रचलति एवं भूतं नवीनं चिंतनं जेषां शिरसः आगतं ते भवन्ति अस्माकं अध्यक्ष पादा हरे कृष्ण शतपथी महोदयः अभिनवं चिंतनं समग्र भारत वर्षे समग्रे राष्ट्रे संस्कृतस्य कथं प्रगतिः स्यात् तदर्थं जेषां मनसि निरन्तरं भावना जागर्ति तादृशाः वन्दनीयाः आचार्याः हरे कृष्ण शतपथी महोदयः अस्माकं अध्यक्ष प्रवराः अस्माकं सर्वेषां प्रियतमाः समग्र राष्ट्रस्य वन्दनीयाः संस्कृत विद्वांसः समग्र धरणीतलस्य अपूर्वाः एवं भूताः प्रतिभासम्पन्नाः विद्वांसः तेषां स्वागतं वयं कुर्मः वाणी सुधा समाजे साम सततं मार्गदर्शिका सादरं स्वागतं तेषां श्री हरे कृष्ण धीमतां एवं भूतं यत् अनुष्ठानं तत्र जे अध्यक्षतां कुर्वन्ति तेषां पट्ट शिष्याः सन्ति बुद्धेश्वर षडङ्गिनः अस्माकं समन्वयकाः वयं पश्यामः ते सर्वदा एव अस्य कार्यक्रमस्य सफलतार्थं न केवलं यतन्ते अपि तु आत्मानं उत्सर्गीकृत्य सर्वदा एव स्वकीयं समग्रं समयं न केवलं समयम् अपि तु धनम् अपि तु बौद्धिकीं प्रतिभां सर्वमेव संयोजयन्ति तेषां कृते अपि वयं स्वागतं कुर्मः व्यासश्रीराजतेजेषां सतां परमचेष्टया परमचेष्टया सामान्या चेष्टा नास्ति अद्य कार्यक्रम संजात आगामी रविवासरे किं भविष्यति कः आगमिष्यति कीदृशं नवीनं विषयं उपस्थापयिष्यति एवं भूतां चिन्तां कृत्वा जे निरन्तरं यतन्ते व्यासश्रीराजतेजेषां सतां परमचेष्टया सस्नेहं स्वागतं तेषां बुद्धेश्वर षडङ्गिनां वयं तेषां स्वागतं कुर्मः न केवलं एतत् अपि तु अत्र मुख्यालोचिका पदे जाः सन्ति सुनेलि देई महाभागः गंगाधर विश्वविद्यालयस्य संस्कृतविभागस्य परमवन्दनीयाः आचार्याः तस्याः अपि स्वागतं वयं कुर्मः सुनेलि विदुषी मुख्या लोचिका सभास्थले तस्या सुस्वागतं कुर्वे सभायां साभिनन्दनं तस्या साभिनन्दनं वयं स्वागतं कुर्मः श्रोष्यामः विषयं श्री हरे कृष्ण मेहर विरचित काव्येषु गवेषणाधारा हरे कृष्ण मेहर महोदयाः अपि कथं काव्यं लिखन्ति कथं तत्र गवेषणा कृतास्ति सम्प्रति कीदृशं कार्यं कर्तव्यं तत्सर्वं श्रोष्यामः हरे कृष्ण मेहर महोदयानां कविता अतीव लालित्यमयी यथा गंगाधर मेहरस्य कविता मनोहारिणी चित्ततोषिका तादृशी एव संस्कृत कविता एतेषां समग्र भारतस्य संस्कृत विदुषां परम प्रिया अस्ति तद्विषये वयं श्रोष्यामः ज्ञास्यामः सुनेलि देई महाभागानां कण्ठतः अस्तु अत्र जे तावत् समवेताः सन्ति बुधशेखराः समग्र भारतवर्षस्य अतः तेषां वयं स्वागतम् अपि कुर्मः देवभाषा प्रणयिनां संगतानां विपश्चितां सादरं स्वागतं कुर्वे व्यासश्री ज्ञानसंसदि वयं भवामः अत्र तेषां सर्वेषां संगतानां विदुषां समग्र भारतवर्षस्य उपस्थितानां विद्वद्धौरेयाणां स्वागतं सुस्वागतं कुर्मः एवं मम अस्माकं कार्यक्रमः अर्गे अग्रे राजतां जयतु भारतं जयतु संस्कृतं। धन्यवादः आचार्यः। वस्तुतः भवतां कृते अहमपि चिन्तयामि
येषां प्रसादात् सकले सुजात साहित्य शास्त्रस्य महान विकास प्रमोद मिश्र गुरुवर्जनां तु सत्कृतेर प्रत्येष अक्षर पुष्पमाला येषां प्रमोद मिश्र महोदयानां गुरुवर्जनां कृते एषा अक्षर पुष्पमाला समर्प्यते भवतां चरणारविन्दे नतिदतिः इदानीं तु वयं प्रकृतं प्रति गमिष्यामः वस्तुतः गवेषणा काले यथा लेखकः किमपि रचयति तदा तु शब्दानां अर्थानां च आवश्यकता वर्तते एतदर्थं ध्वनिकारः वदति यत्नतः प्रत्यभिज्ञेयौ तौ शब्दार्थौ महाकवि तरी गवेषणा काले अपि कवित्व प्रतिभा आगच्छति तत्र के शब्दाः समीचीनाः कुत्र कस्मिन् प्रसंगे केषां शब्दानां चयनं भवेत् केषां अर्थानां चयनं भवेत् तस्य ज्ञानाय अत्र प्रमोद चन्द्र मिश्र वर्याणां स्वागत भाषणं हरे कृष्ण सरस्वती महोदयानां च उद्बोधनं भवति तत्रापि बहवः शब्दाः सन्ति ये तु पूर्णतया व्यङ्ग्यार्थं द्योतयितुं समर्थाः भवन्ति काव्यमार्गे व्यङ्ग्यार्थं विना किमपि नास्ति भवन्तः सर्वे जानन्ति एतदर्थम् आचार्याणां ये शब्दाः प्रियः आचार्यैः ये शब्दाः प्रयुज्यन्ते ते शब्दाः अवश्यं गवेषकैः यत्नतः प्रत्यभिज्ञेयुः अस्तु इदानीं गमिष्यामः सुनीलदेवी महोदयायाः विषये किमपि वक्तव्यं नास्ति सा तु साध्वी अस्माकं कनिष्ठा भगिनी समाजसेवायां सदा सर्वदा रता संस्कृतस्य कृते दत्तप्राणः वाणीविहारे यदा इयं पठितवती तदा तु अहम् अस्माकं भगिनीं जानामि दत्तप्राणः विदुष्यः सदा सर्वदा एव संस्कृतस्य कृते कार्यं करोति अद्य अस्माकं प्रार्थनां मुररीकृत्य हरेकृष्णं मेहेर्महोदयानां काव्यकृतिषु गवेषणाधारा कथं स्यात् तस्मिन् विषये सा पर्यालोचयिष्यति अहम् अनुरुन्धे इदानीं कार्यक्रमम् अग्रे सारयतु सुनलि भगिनी भवतां कृते भवत्याः कृते बहुशः शुभकामनाः अग्रे नमस्ते ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् सामेव सत्तु जिह्वायां वीणा पुस्तकधारिणी मुरारी वल्लभा देवी सर्वशुक्ला सरस्वती मन्नाथ श्री जगन्नाथ मद्गुरुः श्री जगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः अयि महर्षि व्यासदेव राष्ट्रीय प्राच्य गवेषणा केन्द्रस्य सभापतयः बहुषु विश्वविद्यालयेषु कुलपतिचराः मम परम पूज्य गुरवः महर्षि व्यासदेव राष्ट्रीय प्राच्य गवेषणा केन्द्रस्य सभापतयः प्रोफेसर हरेकृष्ण शतपथी महाभागाः अस्य जातीय सम्मेलनस्य जे भवन्ति स्वागतिका आचार्यः परम पूज्यास्पदाः प्रोफेसर डॉक्टर प्रमोद चंद्र महाभागाः अत्र जे मांगलिका आचार्य भवन्ति दुर्गाचरण रथ महाभागाः अद्यतन जातीय सम्मेलनस्य संयोजकः तथा समन्वयकः डॉक्टर बुद्धेश्वर षडंगी महाभागाः अत्र अंतर्जाली उपस्थिताः सर्वे सर्वा सर्वे गुरुवरण्य वराः गुरुवराः सर्वेभ्य सभक्तिकं प्रणतिं विज्ञापयामि अपि च अत्र जे कनिष्ठाः शुद्धछात्राः सन्ति मम मतवि लघुजनाः सन्ति तेभ्य सर्वेभ्य श्रद्धां शुभेच्छां च विज्ञापयामि मम व्याख्यानस्य शीर्षकं भवति
डॉक्टर हरेकृष्ण मेहर विरचित काव्यशु गवेषणाधारा डॉक्टर हरेकृष्ण मेहर महाभागा अद्य जेषां मार्गदर्शनेन अहम् एतत् शोधपत्रं प्रस्तुतवती एतत् व्याख्यानं प्रस्तुतवती तेभ्यः अपि प्रणतिं विज्ञाय अहम् विषयम् अधिकृत्य किञ्चित् वक्तुम् इच्छामि। डॉक्टर हरेकृष्ण मेहर महोदयः उड़ीसा प्रदेशस्य कलाहांडि जिलायाः संप्रति नुआपड़ा जिलारूपेण प्रख्यातस्य सिन्नापाल्ली ग्रामे 65-29 ख्रीष्टाब्दे मे मासस्य पंचम दिनांके जन्मग्रहण अकरोत्। तस्य पितुः नाम कविः नारायण भरसा मेहर मातुः नाम च सुमती देवी। तस्य पितामह कवि मनोहर मेहर पश्चिम ओडिशाया पल्लीकवि रूपेण गणकवि रूपेण च प्रसिद्ध आसीत्। कवि हरेकृष्ण मेहर छात्र अवस्थायाम एव अतीव मेधावी आसीत्। रेभेन्सा विश्वविद्यालयतः कविः स्नातक कक्षायां प्रथम स्थान अधिकृतवान्। सः प्रत्येक कक्षायां प्रथम स्थान अधिकरोति स्म। रेभेन्सा महाविद्यालये स्नातक कक्षायां प्रथम स्थान अधिकृतवान्। बनारस हिंदू विश्वविद्यालये स्नातकोत्तरं पठित्वा सः प्रथम स्थान अधिकृत्य विश्वविद्यालय स्वर्ण पदकम् कृष्णानंद पांडेय सहारन पुरस्मारक स्वर्ण पदकम् काशी राजपदकम् च लब्धवान्। कवि ही 81-29 ख्रीष्टाब्दे 1981 ख्रीष्टाब्दे पीएचडी उपाधि प्राप्तवान्। कवि ही पीएचडी शोध कार्य से शीर्षकम् आसीत् फिलोसॉफिकल रिफ्लेक्शंस इन दि नैषधीय चरितम् अर्थात नैषधीय चरिते प्रतिफलिता दार्शनिक चिंताधारा। शोध प्रबंध अयम 89-29 ख्रीष्टाब्दे पुंथी पुस्तकम कलिकतातः प्रकाशित सन् आंतर्जातिक स्तरे प्रसिद्धि प्राप्त। कवि परंपरायाम हरेकृष्ण मेहर एक सृजनात्मक प्रतिभावान विशेष अभिरुचि संपन्न कवि आसी। स क्रमेण संस्कृत अध्यापक कवि गवेषक समालोचक प्राबंधिक गीतिकार स्वर संयोजक सफल अनुवादक सुवक्ता च अस्ति। अनेक भाषाविदा हरेकृष्ण मेहरेण कृताः संस्कृत हिंदी आंग्लो ओडिया कोशली भाषासु नैकाः मौलिक रचनाः अनुवादाश्च सहोदय समाजे प्रतिता विद्यन्ते। जातीय आंतर्जातिक स्तरेषु विभिन्न मुखपत्र पत्रिकासु तस्य लेखाः प्रकाशिताः सन्ति। तेन विश्व संस्कृत सम्मेलनादिना सार्धम् अनेकेषु जातीय आलोचना चक्रेषु कवि सम्मेलनेषु च सक्रियं योगदानं कृतम्। संस्कृतस्य आधुनिकीकरण दिशायां सरलीकरण दिशायां च सदैव प्रयत्नशीलः भवति। स्व उद्भावित ही मौलिक छंदवि आधुनिक नवगीति रचना स्वरलिपि स्थापनं परिवेषणं च तस्य प्रतिभायाः तस्य कवि प्रतिभायाः विशेषोत्तम अस्ति। उत्कल विश्वविद्यालय सागर विश्वविद्यालयेषु प्रस्तुत शोधग्रंथेषु तस्य कृति विषये शोधात्मक लेखाः अंतर्भुक्ताः सन्ति। आकाशवाणी दूरदर्शन आदिषु तस्य लेखा कविता गीतयश्च प्रसारिताः। आंतर्जातिक जीवनी ग्रंथेषु तस्य परिचयात्मक विवरण प्रकाशित प्राप्यते। ओडिशा साहित्य अकादम्याः स पूर्वतन सदस्य आसीत्। साहित्यिक सांस्कृतिक अनुष्ठान ही अनेक ही साधम सक्रिय रूपेण स संप्रुक्त विद्यते।
अनेक संस्थानां प्रदते ही साहित्यिक समाने हरे कृष्ण मेहर महोदय सभाजित अस्ति तस्मै प्रदत्त सम्मान सु गंगाधर सम्मान 2002 ख्रीष्टाब्दे गंगाधर सारस्वत सम्मान बरपल्लीत 2002 ख्रीष्टाब्दे जयकृष्ण मिश्र काव्य सम्मान कटकत 2003 ख्रीष्टाब्दे विद्यारत्न प्रतिभा सम्मान भुवनेश्वरत 2005 ख्रीष्टाब्दे अवार्ड ऑफ एप्रिसिएशन जयदेव उत्सव नवदिल्ली 2008 ख्रीष्टाब्दे अशोक चंदन स्मारक गंगाधर सम्मान बरपल्ली 2009 ख्रीष्टाब्दे आचार्य प्रफुल्ल चंद्र राय स्मारक सम्मान एकेडमी ऑफ बंगाली पोएट्री कलकत्ता 2010 ख्रीष्टाब्दे हरिप्रिया मुंडा स्मारक गंगाधर मेहर सम्मान बरपल्ली 2010 ख्रीष्टाब्दे नीलमाधव पाणिग्राही सम्मान संबलपुर संबलपुर विश्वविद्यालय 2010 ख्रीष्टाब्दे विश्व संस्कृत दिवस सम्मान भवानीपाटना 2013 ख्रीष्टाब्दे वाचस्पति गणेश्वर रथ वेदांत अलंकार सम्मान भवानीपाटना 2013 ख्रीष्टाब्दे व्यास प्रतिभा सम्मान व्यासश्री प्रख्यात 2023 ख्रीष्टाब्दे इत्यादि प्रमुख सम्मान सन्ति एतत् व्यतिरिक्त बहु साहित्यिक संस्था भी प्रदत्ते हि मानपत्रादिभिः स संवर्धना प्राप्तः कवि हरेकृष्ण मेहरस्य शिक्षागत योग्यता भी प्रशंसनीय उत्कल विश्वविद्यालय संस्कृत स्नातक सम्मान प्रथम श्रेणी प्रथम वाराणसी नगज्या काशी हिंदू विश्वविद्यालय संप्रात उपाधि त्रयम् पुनः डिप्लोमा इन जर्मन 1979 ख्रीष्टाब्दे पुनः 1989 ख्रीष्टाब्दे तस्य पीएचडी शोध प्रबंधम पुंथी पुस्तक संस्था द्वारा प्रकाशित सन आंतर्जातिक स्तरे समारोहित भवति 1981 वर्षत ओडिया शिक्षा सेवायाम शासकीय महाविद्यालय सु कृत अध्यापन स शिष्यजन समादृत ओडिशा प्रदेश से सुनामधन्य संबलपुर स्थित गंगाधर मेहर स्वयं शासित महाविद्यालय स लब्धावसर भूत कृतविद्यन तेन प्रणीतिषु आधुनिक संस्कृत काव्यादिषु विद्यन्ते मातृ गीतिकांजलि पुष्पांजलि विचित्रा सौंदर्य संदर्शन जीवना लेख्यम मौन व्यंजना हासितास्या वयस्या उत्कलीय सत्कला स्तवार्चना स्तवकम सुक्ति कस्तुरिका मेहेरीय छंदमाला इत्यादय मौलिक काव्यकृतयः तेषां विद्यन्ते कविवर राधानाथ राय कृतयः वर्षा इति ओडिया कविता संस्कृत श्लोकानुवाद स्वभाव कवि गंगाधर मेहर विरचितस्य तपस्विनी इति प्रख्यात ओडिया महाकाव्यस्य हिंदी आंग्लो संस्कृत भाषासु तेन अनुवादः कृतः कवि गंगाधर मेहर कृतयः प्रणयवल्लरी अर्घ्यताली चेति ओडिया काव्यः संस्कृत अनुवाद अपि तेन कृत आंग्लो हिंदी ओडिया कोशली प्रमुखासु संस्कृत भिन्न भाषासु अपि कविना हरेकृष्ण मेहरेण अनेकानि मौलिकानि अनुवाद रूपाणि च पुस्तकानि रचितानि कवि हरिकृष्ण मेहर न केवल छंदबद्ध रचनायाम अपितु मुक्त छंद भी कविता प्रणयने अपि प्रवीण आसीत आधुनिकता पुरातन तयोः समन्वयवादी कवि रूपेण स सुप्रसिद्ध कवि स्वयं गीतिकार सुर संयोजक विभाति विविध कवि सम्मेलन सु तस्य गीति कवितादीनां सुस्वर परिवेषणम साहुदी बुद्धि समाद्रियन्ते भारतीय संस्कृति गौरवम तस्य रचनासु
प्रतिफलितं विलोक्यते। आधुनिकी नैव्यशैली संपन्ना च तदीया दृष्टिभंगी परिलक्ष्यते। राजति तस्य काव्येषु पदावली माधुर्य लालित्यमयी अनुप्रास भरिता प्रसाद गुणयुक्ता वैदर्भी रीति संपन्ना च अत्र किमपि काठिन्यं जटिलत्वं दुर्भद्वत्वं वान परिलक्ष्यते। भाषाया सारल्यं सुकुर्माज्यं भाववैशद्यं शब्दयोजनाया वैचित्र्यपूर्ण नैपुण्यं आलंकारिकतया मनोरमं सूक्ष्मा कौशलं रसतीर्णत्वं चित्यादीनि तत्त्वानि कवेः कृतीनां हृदयस्पर्शित्वं प्रकटयन्ति। काव्येषु भावानुकूला ललित पदन्यास समेता चमत्कारिता पाठकानां मानसं हरति। सांगीतिक माधुरी अपि सहृदयानां चित्तमनायासेन समाकर्षितं विमुक्तं समाह्लादितं च कर्तुं समर्था भवति। देशभक्तिः आध्यात्मिकता दार्शनिकता मानवतावाद चिंतनधारा भाव गंभीर्य सहकारेण कलात्मक रूपेण समन्विता दृश्यते तस्य काव्येषु। कांता समेत वचनस्य मनोज्ञम् आलेख्यं कवेः काव्येषु मूर्त रूपेण समंकितम्। तस्य अनुवाद कृतिषु अपि अर्थानुगतायां स्वीय मधुर ललित पदरादि संयोजनायां प्रतिभाया मौलिकता परिलक्ष्यते। हरिकृष्ण मेहरेण रचित मातृ गीतिकांजलिः इति मौलिकं गीतिकाव्यं सांप्रतिक सहोदय पाठक समाजे लोकप्रियं विदुषाम् आदरणीयं च वर्तते। कविना नव्य मौलिक छन्दभिः प्रणीतः पञ्चविंशति संख्याकाः गीतिकाः काव्यस्मिन् संकलितः। काव्यमेत तस्य सर्जनशील प्रतिभाया प्रकृष्टं निदर्शनम्। जीवने समानुभूयमानाः विविधाः विषयाः गीतिकानाम् आधारभूताः विद्यन्ते। स्वप्रणीतः आङ्ग्लानुवादः अपि अस्मिन् काव्ये सन्निवेशितः। राष्ट्रीयस्तरे आन्तर्जातिकस्तरे च अस्य गीतिकाव्यस्य प्रसारार्थम् अनुवादः अयं महान् सहायकः भवति। मातृ गीतिकांजलि काव्ये कविना मेहरेण स्वयमेव प्रदत्ता अस्ति ताल लय समेत ज्ञानं गीतिकानां सांगीतिक महत्व सहित स्वरादि सूचना सातु एवं प्रकार नैव्य शैल्या प्रणीतानां गीतिकानां कृतामया स्वर संयोजनाभ्यासं स्वसामर्थ्य समाश्रया गायनं कर्तुम् अर्हन्ति गीतिकानां स्वरप्रदाः स्वसुविध्यानुसारेण संगीतज्ञ विशारदाः। कविना परम्पराम् अवलम्ब्य मौलिकी नूतन छन्दोराजी रचिता अस्ति। स्वरचना शैली विषये कवि विनक्ति प्रास्ताविके अनुसृत्य परम्पराम् मात्रा छन्दोभिर्मौलिके हि स्व उद्भावीते हि कृतामया गीतिका वलिसुतराम् प्रसाद गुण संपन्ना सदा वधा सदा सया। ललिता मधुरा रसभाव भरा सुकुमार रुचिर नवकाव्य परा प्रिय देव गवि प्रवणा सुखदा मम गीतिरियम कमनीय पदा। गीर्वाण वाणी निराजनार्थम प्रस्तुयते मे गीत्यावलीयम विस्तारयन्ति कांता यथार्थं किञ्चित् विशेषं तत्त्वं स्वकीयम्। पञ्चविंशति गीतिका संबलितस्य अस्य काव्यस्य प्रथम अर्घ्यं भवति वाणी गीतिका। कविना भारतीय साहित्य परंपरा अनुक्रमेण मंगलाचरण रूपे ग्रंथारम्भे पूजिता अस्ति विद्यादेवी संगीत कलादेवी वाग्देवी सरस्वती। कवि एवं प्रस्तुति कवि जननी त्वं सतदल निवासिनी भवसमनी त्वं सुविमला सुवासिनी। अस्मिन् काव्ये मातृगीतिका विश्वगीतिका जीवन गीतिका
पुरुषोत्तम गीतिका प्रबोध गीतिका नारी गीतिका प्रणयिनी गीतिका प्रणयी गीतिका विभू गीतिका शिशु गीतिका नटराज गीतिका शक्ति गीतिका समय गीतिका कलाकर गीतिका अभिज्ञान गीतिका शिव संकल्प गीतिका गायत्री गीतिका भारत भारती गीतिका कवि गीतिका गीता गीतिका संगीत गीतिका दशरूप गीतिका नववर्ष गीतिका देश गीतिका च संबलिता। प्रत्येक गीतिकाया अंते गान विषयिनी ताललयादि सूचना प्रदत्ता अस्ति। जीवनस्य विविध विषया अत्र सन्निवेशिता। गीतिकानां नामानुसारम् एव वर्ण्य विषया संकेतिता सन्ति। आधुनिक संस्कृते प्रसिद्ध गीतिकविना आचार्य श्रीनिवास रथ महोदयेन मातृ गीतिकांजलि काव्यस्य विषये अभिमतं प्रदत्तम् अस्ति। विदग्ध सुलभैः स्वप्रणीते श्लोकैः सह तस्य गद्यपंक्तिः विशेषण विशेषेण प्रणीतया। तस्य मन्तव्यस्य केदंश एवं संस्कृत नवगीति रचना कविना श्री हरेकृष्ण मेहरेण मातृ गीतिकांजलि रीति प्रकाशताम् आनीयते। पञ्चविंशति गीतिका अलंकृतः स्वरचित गीतिका काव्य संग्रह संग्रहे अस्मिन् कवित्य बोध बंधुरा गीतिका विविध विषय भासुरा दीप्यन्ते। भारतीय कवितासु गीतिकाव्य परंपरा भक्ति रसायन भूता वितनति समेषाम् आनन्दम्। प्रस्तावना पद्येषु गीर्वाण वाणी निराजनार्थं प्रस्तूयते मे गीत्यावलियम् इति स्वयं विनिवेद्य कविरासास्ते। भवतु गौरव सौरव भास्वरा विजयिनी मम देश परंपरा। मातृ गीतिकांजलि पद्येषु परंपरा अनुगता अपि नूतन पद्यरचना शक्तिः सुतरां प्रीणाति। रवि संकाशः स्वयं प्रकाशः संसारणि त्वम् अनन्ता प्रकाशः। अबलं सबलं शुष्कं सजलं स्वेदं कुरुते सरलं वक्रम् एवं रूपेण श्री हरेकृष्ण मेहर से कविता विषय अपि आचार्य रथ महाभाग से मंतव्यम अपि प्रणिधेयम्। आयुष्मता हरेकृष्णेन मन्ये कवित्व बीजरूप संस्कार विशेष कुल परंपराया अर्जित जतस्य पितामह श्री मनोहर मेहर नामाजनी सरस प्रणीतिनाम आकर कवि कविता सित कीर्ति तद्वदेव अस्य जनयिता श्री नारायण अपि कवि पदपि मध्यस्ते अनितर साधारणी। अथच केचन अत्र कुलं परंपरा अधिगत संस्कार रूपेण कवित्व विजयता शक्तिं च न मन्यते। ते तु देवता प्रसाद जन्यम अदृष्टमेव कवित्व शक्ति कारणम् इति तदात्मक एव संस्कार इति स्वीकुर्वन्ति। यथा तथा वा भवतु उभयथा अपि प्रतिपद्यत एव अत्र कवयित्री संस्कारवत्त्वं। तत्रापि सुरवाणी शरणोऽयं प्रस्तोति मातृ गीतिकांजलिं बहुतर अभ्यास व्युत्पत्तिं लभ्यं। तथा च कवित्वं जायते शक्तिर्वधते अभ्यास जगतः अस्य चारुत्व निष्पतौ व्युत्पत्तिस्तु गरीयसि। इत्युक्त दिश्या वाग्देवता प्रसादात् कालक्रमेण चारु चारुतरं च संपश्यते संस्कृत कविता वनी कृत पदस्य आयुष्मत हरेकृष्ण मेहरस्य काव्यम् इत्याशास्महे। निबन्धाञ्जलि कविरयं सदाशिषा जोजयितव्य भवति भावकैश्च भूयश्च श्री हरेकृष्ण मेहर रचित गीतिकांजलि भद्रं वितनुतां लोके तनुतां च कवे जसः।
पुनश्च गीतिका मातृगीतिकाञ्जलि काव्यस्य उपरि आचार्य राजेन्द्र मिश्र महोदयेन प्रस्तुतायां पाण्डित्यपूर्णायां दीर्घलेखायां भूमिकायां गीतितत्त्वस्य विशदं विवेचन विलक्यते। गीतेः संज्ञा विचरणा प्रसंगे तेन सामवेदात् आरभ्य महाकवि कालिदास शूद्रक राजशिखर आनंदवर्धन अभिनव गुप्त प्रमुखी सुकवि जनैः समीक्षक प्रबरैश्च प्रसंग क्रमेण प्रतिपादितानां गीति गीत गान गेय शब्दानां सविस्तरम् आलोकपातः दृश्यते। गीतिकाव्यस्य स्वतंत्रा संज्ञा यद्यपि केनचित् पूर्व विदुषा न निरूपता तथापि आचार्य मिश्रेण पूर्वसूरी कविभिः कृतानां गीत विषयक श्लोकानां विचारणा पूर्वकं तन्मध्ये गीतिकायाः निजस्य रूप संज्ञा समुद्भासितः। प्रस्तुत गीतिकाव्यस्य उपरि भूमिकायां मन्तव्यन्ति एवम् अस्ति आचार्य अभिराज राजेन्द्र मिश्रस्य सुपथित जशस मेहर कवि नन्यतमा काव्यकृति मातृ गीतिकाञ्जलि नाम्नि सम्प्रति प्रकाश्यते। गीतिकाव्ये अस्मिन् पञ्चविंशति मितानि ललिता ललितानि गीतानि वर्तन्ते विविध विषयिणि जाने पठम पठम रस उद्रेक मुकुलितम् जायते सहृदय मनसम् सरला सरलैः भाव प्रतनन क्षमैः पदेहि इमा गीतिका गेयत्वं मनोहारित्वं ललित्यं भावान्वितत्वं चेति पूर्व उल्लिखितं गीत वैशिष्ट्य जातं संपृक्तया सम्यक्तया बिभ्रति इति सचेतसा एव प्रमाणम्। मौलिक भावना प्रायेण सर्वासैव गीतिषु समुपलभ्यन्ते। मातृगीतिका अस्य काव्यस्य द्वितीया गीतिः रूपक ताल गान बधायाम अस्याम वर्णितम अस्ति भारत मातुः महनीय गुणावली अस्य पंक्तिरेका उदाहरण रूपेण प्रदीयते। जयतु जननी जन्मभूमि भव्य भुवनम भारतम विजयतम नो वंदनीयम सुंदरम धारामृतम विभर्ति भूति संपदम राष्ट्रमिदम हि संपदम वैरी लोचन बाष्पदम सत्कलाया आस्पदम सांस्कृतिक्या एकतायाः पुंजिता संजीवनी मंगलमयी रंग ललिता निखिल सुखदा लेखनी प्रेम जगतम जैत्रगीतम विबुध हृदये झंकृतम विजयतम नो वंदनीयम सुंदरम धामामृतम भव्य भुवनम भारतम। जीवन गीतिकाय मानव प्रति उद्बोधन समेतम कविना जीवन से समुजल दिशा प्रति आलोकपात कृत नैसर्गिक विभावादीना शिक्षणीय तत्व अस्माकं कृते आहरण योग्यानि भवन्ति इति कविः मतम। मानवतायाः आत्मिक संबंधम दर्शयन कवि कथयति पश्य मधुमयम विश्वमीश्वरम तृप्तिम शांतिम हृदि सर्वेषाम साधय सारम परोपकारम लभस्व कीर्तिम सफल शुभेषाम मानवतायाः कलय महत्वम चिरंतनम परिचिन्तय तत्त्वम सकलात्मनि सद्भावनम जीवनम सुंदरम सुंदरम तनुतपवनम। संगीत कलाप्रिय कविः संगीत विषय अपी न नीरव मुख समग्र विश्व ब्रह्मांडे क्षुद्र कीटान मनुष्यम जावत निसर्गस्य सर्व विभावेषु ब्रह्मनादस्य परिव्याप्तिम प्रतिपादयति कविः। यथा विधातु प्रांगणम वितर्तम संगीतमयम प्रकृत्याः प्रतिकणम नियतम युततालयम पल्लवी प्रफुल्ल कुसुमावल्लरी गति मंदम नृत्यति छंद सुंदरी सुनी नदत कंकणम स्फुट भाव कलाभिनयम प्रकृत्याः प्रतीकणम नियतम जुततालयम विततम संगीतमयम। पुरातन नूतन मौलिक रूपकल्प योजनाया दाम्पत्य प्रणयस्य समंकितम अपि अस्ति मनोज्ञ चित्रम प्रणय गीतिका
प्रणयिनी गीतिका चेति गीति जुगले पद्यमेकं प्रस्तुयते यत्रा प्रणयी प्रणयिनीं प्रति सुवचनं विविध रूपकल्प माध्यमेन प्रकाशयति लीलात्वं लोलात्वं प्रणय प्रणीत दोलात्वं रूपत्वं असि समशोभना ध्वनेर मंजुला व्यंजना मम ममोर उद्भार उद्गारस्य वा विभाविता कविता नवा प्रियाभिलाषा मधुर भाषा भावाश्लिष्ट निचोलात्वं लीलात्वं लोलात्वं अस्माकं भारतवर्षस्य प्राकृतिक वैभव सौंदर्य वर्णन वर्णना समेतं देशात्म बोधकतां दर्शयन् कविः देशगीतिकां प्रस्तौति अत्र लालित्य माधुर्यपूर्ण शब्द संयोजनायां पद्यमेकं उदाहरण रूपेण प्रदीयते अम्बुधि विधौत सुमधुर चरण विलासः गंगा सलिले सलिल सुललित हासा कुसुमा रामे रसभर सुरभि समीरा तरुवर पुंजे रंजित मंजु शरीरा विहंग गाने मंगल गाने विहंग ताने मंगल गाने श्यामल सस्या विजयते भारत माता परम नमस्या विजयते स्वतंत्रताया रणवीराणाम सफल तपस्या विजयते सौंदर्य संदर्शन इति कवि हरेकृष्ण मेहरस्य काव्ये कविना हरेकृष्ण मेहरेण सौंदर्यस्य तत्त्वम् स्वरूपम सौंदर्यानुभूति सौंदर्य अनुभवी इत्यादय विषय विशद प्रतिपादिता वस्तुतः मानवस्य रुच्यनुसारमेव सौंदर्यम अनुभूयते क्षणे क्षणे यत् नवताम् उपेति तदेव रूपम रमणीयतया इति माघ कवि उक्तिः सुविदिता कविना मेहरेण सत्यस्य शिवस्य च समावेश सुन्दरेण सह विहितः कविः निगदति यत् अज्ञजनस्य कृते सौन्दर्यं रुचिकर न भवति सत्यं शिवं सुन्दरम् अत्र लोके प्रसिद्धम् एतत् त्रितयं विभाति जानाति नित्यं खलु तत्त्वदर्शी नाज्ञाय किञ्चित् सोदते मनोज्ञम् व्यक्तानुसारं सौन्दर्यानुभूति स्वतन्त्रा भवतीति कविः मतं पोषयति मम तब अन्यस्य नयनेषु सौंदर्य अनुभूति कविना वर्णिता अस्ति एवं मत्नेत्रय यत् प्रतिभाति सुंदरम तन्नेत्रयो स्तन न भवे तथा विधम जदन्य नेत्रम रुचिरम प्रपश्यतः तथैव नैतत् ममते च नेत्रयः परन्तु किञ्चित् भुवि वस्तु विद्यते विचित्रम एवं रचितम विधात्रा जद्वई जनानां जगतां समेषां नेत्राणि पश्यन्ति सदैव सुंदरम सौंदर्यम बाह्यम आभ्यंतरम चेति द्वि प्रकारकं भवति इति कवेर मतम अन्यत्र सौंदर्यम इति कवितायां कविः शब्द स्पर्श रूप रस गंध माध्यमेन सौंदर्यम प्रतिपादयति यथा नायिका रूप वर्णना प्रसंगे कविः व्यतिरेक अनुप्रास प्रभृति अलंकार योजना समेत सपद लालित्यम माधुर्य समन्वित व्यक्ति नेत्र निर्जित नीलोत्पलायाः दीप्ति पलायित चपलायाः कांताः कांत कुंतलायाः समलं कृतभूतलायाः विलोक्य लपन मतंद्र ध्रुत म्लानी सलाजम जलद जाल मध्ये सभी मान मात्मनम गोपायते बराक राका जानी कलंक लेखांकित कले वर कलितामृत किरण अपि कलाकार
जीवनालक्ष्यम इति कवे हे काव्य जीवनस्य विचित्र तत्वानि वर्णितानि कविना आधुनिकता नामना कथम विज्ञापन प्रचारणादिकं प्रदर्शनं चलति सारा सरय महत्व विवेचनम सहितं कविः वर्णयति। जुगमिदं प्रदर्शनस्य आत्मदिन्दिम्ब वादनस्य निम्न मानस्यापि बहुमान प्रतिपादनस्य दग्धाननस्यापि प्रसादन लिप्त लिप्त वदनस्य शून्य गर्भस्यापि बाह्य पूर्णता पादनस्य शुष्क वस्तुनापि सरसास्वादनस्य निज दशाच्छादनस्य जनता प्रसादनस्य आधुनिकता नामना दिक्त मानस उन्मादनस्य। अस्य काव्यस्य जीवन संबंधी एका पंक्ति कवे मुक्त छंदसा प्रणीता यथा जीवनम नाम विहंगम अवसाद शून्यांग नीड गृहंगम हृदय वैमिनी विहरति प्रसारित पक्ष सुलक्ष्यम प्रति वितरण मंजुलम गुंजित काकलिम मधुर रीत्या गीत्यावली समालाधित स्थावर जंगम प्रपंचित पंचम सुर विहंगम। भारतीय संस्कृत समुद्घोषित सत्यमेव जयते नानुरुतम मुंडक उपनिषदि उक्तम पुराण काव्यादिषु सत्यासत्य संघर्षे सत्यस्य विजय सर्वत्र प्रतिपादित वर्तते। कविना हरेकृष्ण मेहरेण सत्यस्य उपरि नैका कविता रचिता ज्योतिस्वरूपम वन्नीतमम वन्नीसमम सत्यम दर्शयन मौनव्यंजन काव्ये कवि ही कथयति असत्यस्य विजय मायाच्छन्नः सत्यमेव धर्म चिरंतनः सर्वोपरि परिणामे सत्यमेव जयते द्वंद्वग्राम्य संग्रामे जयति ज्योति यथा निरस्त तमः स्तुमम अधकृत अपि कृशानुरुद्धगामी सर्वथा न कदापि भजते विलमम। मौनव्यंजना इति कवितायां कवि मौनभावस्य निरवतायाः निगूढत्वं विशेषत्वं च वर्णयति उपमा जमक अनुप्रासादिभि अलंकारे तथा हि कदाचित् स्वल्प कथनेन अपि प्रकाशताम् अभ्येति बहुभिप्रायः यथा व्यंजना रंजिता अभिधा कदाचित् वचनो उच्चारणं विनापि अंतरिकाशयः प्रकाशताम् जाति बहुधा कदाचित् वाचालतयापि समोचारितैर् बहुवचनैः नाभिव्यज्यति ममर भावना सुविशदम् तुष्णी भावोपि कदाचित् अभिव्यनक्ति मुखरताम् कदाचित् मुखरतापि मुखरता नीरवतम् भजते अभ्यंतराभिप्रायम् प्रकाशयितुम्। संप्रति प्रचलितानां हाइकु सिज्जो तनका नामकानां विदेशीय छंदसां प्रयोगोपि कवि मिहिरेण कृत अस्ति। हसितास्य वयस्य इति काव्ये स्वनाम्ना यथार्थ शीर्षके अत्र हाइकु नाम्ना छंदसा रचितया कविता एकम् उदाहरणम् बामनी काया विद्धुम लब्धुम उत्थिता घर्मक्ता भ्रष्टा। कवि मिहिरेण तनका छंदसाम रचिता सामाजिक समस्या परका एका पंक्ति अपि प्रस्तुयते। दैनदा वन्या अधन्या गृहशून्या द्रवीण बंधः कर्मीणां निर्मीयते प्रवहयते अर्थ धारा। भावना इति कवितायां भारतीय संस्कृतिः शाश्वत मूल्यबोधं दर्शयन् कविः देशभक्तिं सूचयति यथा जा वैदिकी राज्य वरेई महस्वती मनीषिभिः सत् प्रतिभां वितन्वति प्रकीर्तिता विश्वजनिना दर्शना मान्येव सा मानवतेति भावना।
उदाता कंठी भूमि विश्व बंधुता विधि अतेजा नेतराम जनेर नुता महानुभावा मोहनीय चेतना सनातनी शैव विभाति भावना जातीय संघाति प्रतिष्ठार्थम कवि मतम पोषयति जत भारतस्य निवासिनः केवलं नागरिका न भवेयु अपितु भारतीय भावसंपन्ना संतः मातृभूमिं प्रति भक्तिपराः स्युः कबीर वदति किं चेष्टकैर् बहुधन्यै रूपलैः स्यावा नात्मीयता यदि गृहे परिवार भावा किं देश नागरिकता कुरुते धृतासना नेस्ता यदि सो हृदि राष्ट्रीय तेति भावना जनेषु परस्परम अविश्वासम पारिवारिक शांतिभंगम नारी निर्यातनम दुर्बलानाम उपरि दुष्कर्मा अत्याचारादिकम च विख्य कवि सांप्रतिक समाजस्य प्रदूषितम कलुषितम पर्यावरणम सूचयति दुशासनादि चरित्राणाम कुकर्माणि दृश्यन्ते कृष्णादय रक्षका न लभ्यन्ते इति सखेद कवि कथयति अद्यापि विद्यन्ते मंथराः दासरथये दर्शयितुं काननस्य पन्थानम् पकेयो विवेकिन सत्पराः अन्त हरन्ति बहुमान स्थानम् अद्यापि भ्रमन्ति रावणाः बहु वैदेही हरण प्रवणाः कुर्वन्ति द्रुतम् उपद्रवम् जयद्रथाः पर द्वारा अपहरणार्थम् समारूढ रथा बाष्प पुनाश्रु तुष्य बाष्प पुना चतुष्पद्यः अद्यापि खिद्यन्ते समुपद्रुता द्रौपद्यः सरव्या दुशासनानां केश कर्षण धर्षण लालसानां भीष्मास्तु तुष्णीकृत वस्माण यनुस्नाः अपेक्षन्ते कदा रक्षिष्यन्ति श्रीकृष्णः कवि ही मातृगीतिकांजलि इति काव्ये नारी लक्ष्मी रूपिणी देवी स्वरूपा स्वगृहिणी प्रेम स्नेह ममतामयी इति नारी गीतिकायां नारी गौरवं प्रशंसति परंतु अन्यत्र खलनायिका भूताया नाज्यहा निष्ठुरतां प्रति स्वरम उत्तल्य आक्षेपति सांप्रतिक समाजे जौतुक धनलोलोपे ही निर्देह शुश्रूगणे ही निर्मम निष्पीडिता वधुजनः करुण परिणतिं लभन्ते इति कविः नारीणां दुर्दशां वर्णयति यथा नारी एव नारीणां हन्त्री कम्पते जया संपापातिन्या लोकहृदयतन्त्री परिणतवेदिकायां युवत्यः जौतुकज्वलाया मार्जववत्यः वलीभवन्ति विवाहिताः तयैव स पारुष्यम बहु दूर वाहिता पुनश्च सांप्रतिक समाजे राजनीतिक स्थिति जनताया निरीहत्वं च दर्शयन् कविः भ्रष्टाचार दूरीकरणार्थं जनजागरणं एव मोहसधम इति मतं पोषयति मोहसधम इति कवितायां यथा घोटाला घोटकः सत्वरं धावन्ति प्रशस्त राजमार्गे धूलि धूमावृत्तम कृत्वा चत्वरम प्रखर खुर उत्क्षेपणे ही पश्चात भागे दुर्नय मारात्मक व्याधि भूय प्रतिक्षेत्रम शनि शनि खादति देशगात्रम चेष्टते नितराम राष्ट्रस्य पंगुत्वम विधातुम गणतंत्रांगेषु वराकी जनता न जानाति मुद्रित नेत्रा केवलं दृष्टिं दधाति जनजागरणं एव महुषधं कर्तुं भ्रष्टाचार व्याधिवधं संस्कार समुच्चार एव महामंत्र सुसंचालित जनतंत्र यंत्रः पुष्पांजलि विचित्रा इति काव्ये मेहरा कवेः नाना रुचि संपन्नानां पद्यानां गीतिनां च वैचित्र्यं लक्ष्यते
अत्र आदौ भारत्याः भारतीय संस्कृत्याश्च गौरवं प्रशंसन कविः प्रस्तौतति स्वमौलिक छन्दसा प्रणीतं गीतं इदं यथा विजयते तरं ओंकार भारती संस्कार भारती शुचि वर्णम अंतःकरणम शुचि भव्या प्रतिभा विभास्वती भारतीयं साहित्य शिल्प स्थापत्यादिकं भौगोलिकं सांस्कृतिकं महत्त्वं च प्रख्यापयन् कविः देशात्मबोधकत्वं वर्णयति संगति सूत्रा भारत पुत्रा मैत्री भरणे शांति भावना धार्या नियतम पर्यावरणे मातृपदे मंगलास्पदे प्रणतिर नो नितरम भक्तिमती विजयति त्वरम ओंकार भारती संस्कार भारती कबीना मेहरेण स्वीय मौलिक नव्य छंदसा प्रणीतम पर्यावरण परकम हृदयम पद्यमेक प्रस्तुयते शांति मंत्र जयतु नितरम शून्य गाने प्रेम गंगा बहतु सुजला ऐक्यताने भातु पर्यावरण अमलम दिक विताने जातु हिंसा ध्वंस मजिरम सनिधाने अवतु पवन मुक्त गगनम स्वच्छ परिमल धूत सदनम दुषणानम पर्व जातु पराहतम प्रीति मैत्री बोधना हार्दिक सद्भावना हंतु सर्वम वैर बर्बर पर्वतम भातु सत्यम सुंदरम शिव समतम शाश्वतम प्रकृति मानव संगतम अन्य एक कविता कुहु कुजनम इति अत्र उल्लेखम अर्हति प्रेम परका पिक वसंत तारुण्य प्रकाशिका कवि प्रस्तौति कोकिलस्य कुहु कुहु कुजनम किम निसर्ग देवमंत्र पूजनम रागरंग मंगला शोभते शुभांगना भाववीति चंचला कांचनी वरानना एहिरे धीरे मानिनी जनस्य मानभंजनम कोकिलस्य कुहु कुहु कुजनम पुष्पांजलि विचित्रा काव्यात एका गजल लतिका गजल गीति ही प्रिय मिलनम इति प्रणय परका उदाहरण नायिका मुखीन मिलन विरह विषय कवि रागानुकूलम प्रस्तुति यथा प्रिय मिलनम जदा भवेन नूनम मे सौर भुवनम प्रतीयते न्यूनम मे शशि विरहे कुमुदवती नो कुला स्वम हृदयम प्रियम विना दूनम मे पिका विरुद्धे सुमंजुलम संजातम श्री सहितम विमहितम मौनमे कवि ही ओडिशाया ऐतिह्यम गौरवम च मधुर व्यनक्ति उत्कलीय सत्कला इति काव्ये तस्य मधुर ललित पद्यमेकम उदाहरण रूपेण प्रदीयते शिल्प कल्पना स्पंदित मंदिर माला अनिंद्य रूपा वंदित सुंदर भाला निसर्ग देव्या रंग सुविशाल साला मंगल भंग्या वाङ्मय मयूख जला मंदा किनीव पुनति नाशित मंदा संस्कृति सुरुचा संचारित मकरंदा वसुंधराशा सिंधु विलासा स्निग्ध वंदना महियताम उत्कल जननी सत्कला धना महियताम उत्कल जननी सत्कल धना महियतम हरिकृष्ण मेर कृत्या स्तवार्चन स्तवकम इति कृति भक्ति प्रार्थना वंदना रूपाणाम पद्यानाम समाहार होता अत्र श्री जगन्नाथ प्रार्थना इति कवितया श्लोक युगम इत्थम भवति शुभम सुभद्रा बलभद्र संगतम नमामि नाथम जगतम वरेण्यम ओंकार रूपम भुविदारु दैवतम वेदांत वेद्यम महतम शरण्यम मैत्रीम प्रशांतिम सुखदम चिरंतनम तनोतु विश्वे तव नाम चिंतनम आत्मीयतम आत्मीयता रूप रस महियतम प्रभो जगन्नाथ कृपा विधीयतम
कबे आया ही दुर्गे इति कविता है ललित मधुरम भाव भरितम श्लोकम कथयति श्लोकेन कथयति आया ही दुर्गे वरदा महायुधा के दुष्ट विध्वंसिनी धर्मधारिणी गंगाधरार्धांगी निधेहि मंगलम तवानुकंपा हृदयम पुनातुनः अस्माकम् अंतःकरण प्रदूषणम् भस्मी कुरुत्वम् तमसा निरासिनी सर्वाणि पवित्रय स्वयं विधाय पर्यावरणम् सुनिर्मलम् उपदुक्तिषु उदाहरणेषु कवि हरेकृष्णस्य साङ्गीतिकतया गीति कवितया मुक्त छान्दस कवितायाश्च मौलिक परिचयं समुपलभ्यते एतत् सर्वं दिग्दर्शन मात्रं कविः अनुवाद वैशिष्ट्यं स्वभाव कवि गंगाधर मेहर प्रणीतस्य तपस्विनी इति प्रख्यातस्य ओडिया महाकाव्यस्य हरेकृष्ण मेहरेण आंग्ल हिंदी संस्कृत भाषानुदितानां पुस्तकानां प्रसारणं आंतर्जातिक स्तरे समुपलभ्यते अंतर्जाल स्थानेषु अपि सर्वं त्रयं दर्शनीयं वाल्मीकि रामायणीयं सीता वनवास विषयं समवलम्ब्यं कृतमिदं महाकाव्यं अस्य सारत्वत्वं साहित्यदर्पण उक्तं महाकाव्य लक्षण निरूपणादिकम् आश्रित्य निज भाषाया संस्कृत अनुवादकेन कविना एवं प्रस्तुति जत तपस्विनी महाकाव्यम स्वभाव कविना कृतम गंगाधर मेहरेण रंगायितम सुवर्णकम जानकी नायिका जत्र श्रीराम सहधर्मिणी सती शिरो मणि साध्वी पतिव्रता तपस्विनी सर्गा एका दश ख्याता छंदो रागे अलंकृता ग्रंथाद्यम प्रार्थना वस्तु निर्देशात्मक मंगलम निर्वासन तोरम वृत्तम रामपत्न्या प्रकीर्तितम सीतायाश्च तपस्तज्या विभा कबे रविप्सिता वाणी भाव मयि स्निग्धा प्रधान करुणारसह दर्शनीयम निसर्गस्य चित्रणम चात्र मंजुलम मौलिक उद्भावना भाती कबेरात्रम स्वतंत्रता सौरभम भारतीयम च सांस्कृतिकम सुसंभृतम सीता चरितम आश्रित विशेषेण विनिर्मितम वक्तुम ही शक्यते काव्यम सीतायनम इति स्मृतम ओडिया मूल भाषाया कृत संस्कृत भाषाया मम काव्यानुवाद अयम मोदय तु शतम जनः अस्य चतुर्थ सर्गे वाल्मीकि मुनि आश्रमे उषा वर्णना विशेषण लोकप्रिया तथा ही मंगले अयला उषा विकच राजीव दुषा जानकी दर्शन तृषा हृदय वही कर पल्लवे निहार मुक्ता धरी उपहार सतींक वासबाहार प्रांगणे रही कलकंठ कंठे कहिला दर्शन दिया सती राति पहिला कवि हरेकृष्ण मेहर से सुखिया शैल्या संस्कृत अनुवादम एतत् भवति मंगलम समागता सौम्यांगना उषा व्याकोसार बिंद लोचना वैदेही दर्शनाभिलाषम वहंती सो हृदय पल्लव कर द्वये निहार मुक्तिक प्रकर उपहारम दधाना सती निलय बही रंगणे विद्यमाना अभासत कोकिल कंठ स्वना सुनरी दर्शनम देही सती प्रभाता विभावरी दशम सर्गे प्रसंग कर्मेण महाकाव्य से करुण प्रधानत्व सूचितम अस्ति ओडिया मूलम पद्यम एवं रूपम रस रत्नमय काव्य शिखरी विराजंती जहि राम केसरी रावण बारण रक्तधार बहई झर्जर निझराकार कांदंती सिंघी कंदरे रही दंती दंताघात वेदना सही हरेकृष्ण मेहरस संस्कृत अनुवादे सुखी पदशैल्या प्रस्तुयते इदम रस रत्न परिपूर्ण काव्य पर्वत वर्तते
श्रीराम चंद्र मुर्गेन्द्र जत्र विराजते दश कंधर सिंधुरस्य रुधिराधारा प्रवहति झर्जरम निर्जरिणी क्रंदति तद्गिरि कंदरागारा विश्वाह्य दंतावल दंताघात क्लेशम केशरिणी। अनुवादे अपि मूल भाव सुरक्षा समेता स्वीय नूतन पद संयोजना कवि हरिकृत मेहर पतिभाय मौलिकता प्रतिपादयति मुक्त छंदधारया स पदेशु व्यवहितम अव्यवहितम च उपधा मिलनम नून प्रणिधे मात्र महाकाव्य अस्य निदर्शनम एतत् उदाहरणम भवति। कवि हरेकृष्ण मेहर सांप्रतिक संस्कृत वाङ्मये विशेषतः काव्य साहित्ये स्वकीय काव्य गुण दृष्ट्या स्वतंत्र प्रतिष्ठा लभते। कवि काव्यानां विषये आलोचना चक्रेषु गवेषणा ग्रंथादिषु च चर्चा कृता उपलभ्यते। कवि कतिपय कृतय पुस्तक रूपेण प्रकाशिता सन्ति नैषत महाकाव्य दार्शनिक प्रतिफलन विषयक तस्य शोधग्रंथम नून प्रशंसा अर्ह आधुनिक विज्ञान युगे अंतर्जालेषु कवि कृतीनां लेखा प्रसारिताश्च विलक्ष्यन्ते संस्कृत भाषाया तस्य साहित्ये च आधुनिक प्रयोग प्रसार विषयेषु कवि हरेकृष्णस्य विशिष्टम अवदानम विद्यते। तस्य काव्यकृतिषु पारंपरिकता सहित आधुनिक दृष्टिभंगी विराजते नूतनत्व मौलिकत्व च दीप्यते प्राणी जीवनस्य विभिन्न समस्याः ता समाधानादिका विषयश्च निजस्व माधुर्यपूर्ण मनोहारी पदावली माध्यमेन तस्य काव्यसु समुपन्यस्ताः सन्ति। भारतीय प्राच्य संस्कृति गौरवम तेषु सम्यक् प्रतिफलितम् कवेः हरेकृष्ण मेहरस्य बहुमुखी प्रतिभा नूतन पुरातन समन्वयेन संप्रसारिता लक्ष्यते। तस्य सुकुमार भव्य काव्य कौशलेन कलामयी लीलावती सुरभारती सुतराम सुप्रसन्ना सुदीप्ता च भ्राजते। आधुनिक संस्कृत साहित्य परिधो तस्य मेहरा कवेः काव्य कविता सफल अर्थ नितराम उपाध्याय शुद्धि भी समाधारणीयश्च विभान्ति। अद्यापि कवि हरेकृष्ण मेहर सारस्वत साधनायां लिप्ताः वर्तन्ते ते महाभागा तेषां महाभागानां मार्गदर्शनेन अहम् एतत् प्रस्तुतवती। पुनः तेषां महाभागानां दीर्घजीवनम् अहम् कामये। तेषां सारस्वत साधना निरवच्छिन्न भावेन एवं प्रभवतु। गंगा हरेकृष्ण मेहर विरचित काव्यसु गवेषणा अहम् एकम द्वयम् द्वयम् शोधप्रबन्ध द्वयम् हरेकृष्ण मेहरस्य उपरि हरेकृष्ण मेहरस्य काव्यसु उपरि विरचितम् पुनः एक शोधपत्रम् अपि प्रकाशितम् अस्ति प्राच्यप्रज्ञा शोधपत्रिकायां। एतत् विहाय हरेकृष्ण मेहरस्य काव्यकृतिषु बहूनि शोधकार्याणि अपेक्षन्ते यथा हरेकृष्ण मेहर काव्यकृतिषु मानविक मूल्यबोधः यथा हरेकृष्ण मेहर काव्यकृतिषु जीवनचरित्रम् हरेकृष्ण मेहर काव्यकृतिषु नारीचरित्रम् हरेकृष्ण मेहर काव्यकृतिषु जीवन चित्रणम प्रकृति चित्रणम नारी चित्रणम पुनः हरेकृष्ण मेहरस्य प्रत्येक ग्रंथस्य उपरि एकम एकम शोध प्रबंधम अपि कर्तुं शक्यन्ते। यतो हि राष्ट्रीय शोध संस्थान पक्षतः सस्मिता साहू हरेकृष्ण मेहर कवेः सामूहिक ग्रंथानाम उपरि शोध कार्यम कृतवती परंतु एकस्य एकस्य ग्रंथस्य उपरि यदि शोध कार्यम स्यात् तहि कवेः हरेकृष्ण मेहरस्य दृष्टिभंगी ही आउ समाजस्य प्रति तेषाम अवदानम पूर्ण रूपेण ज्ञातुं सर्वे समर्था भविष्यन्ति।
इत्युक्त्वा अहं विरमामि। जयतु संस्कृतं, जयतु भारतम्। सुनीलि देवी महोदया एवं सम्यक्तया हरे कृष्ण मेहर महोदयानां काव्यकृतिषु भविष्यान्धारा शीर्षकमुदीकृत्य स्वकीयं वचनामृतम् अस्माकं पुरस्तात् उपस्थापितं। वस्तुतः इमे प्राचीन शैलीम् उररीकृत्य रचयितुं शक्यमः, नवीनां शैलीम् उररीकृत्य लिखितुं शक्यमः। इत्येतेषां जमकानुप्रासाद्य अलङ्कारे अप्रतिहता गतिः सर्वैः अनुभूयते। स्वतन्त्रं वैशिष्ट्यं भवति ताललयात्मकं गीतं लिखितुम् इमे पूर्णतया एव दक्षः। अत एव ताललयम् उररीकृत्य अपि हरिकृष्णमेहर्महोदयानां कृतिषु गवेषणधारा चालयितुं शक्यते। ये गवेषकाः सन्ति ते तेषाम् अनुवादशैलीम् उररीकृत्य स्वतन्त्रतया अनुवादकाव्ये आलङ्कारिकविशेषणम् इति विषयम् उररीकृत्य अथवा केवलं तत्र ये अलङ्कारा येषाम् अलङ्कारानां प्रयोगः अस्ति तत् उररीकृत्य अपि ते गवेषणं कर्तुं शक्नुवन्ति। उत्कलभाषया याः रचनाः प्राप्यन्ते तासां रचनानाम् उपरि संस्कृतसाहित्यस्य यः प्रभावः, काव्यशास्त्रस्य यः प्रभावः तदपि कर्तुं शक्यते। विशेषतया भवति स्वतन्त्र राष्ट्रभक्ति राष्ट्रभावना इति विषयम् उररीकृत्य हरेकृष्ण मेहर्महोदयानां रचना वर्तते। तत्तेषु तेषु विषयेषु वयं तावत् गवेषणं कर्तुं प्रभवामः। अस्माकं प्रशान्तमहलामहोदयाः अपि समागताः सन्ति, तेषां कृते स्वागतम्। इदानीं तु धन्यवादस्य कालः, अतः अहं सम्प्रार्थे महलामहोदया ये सन्ति तर्हि धन्यवादार्पणं कुर्वन्तु। अत्र उपस्थितेभ्यः सर्वेभ्यः इदानीं धन्यवादम् अर्पयामि। अद्य जे अस्माकं मुख्य आलोचिका रूपेण आसन् ताः अस्माकं समेषां परिचिताः डाक्टर् सुनीलि देवी महोदयः। इमाः भवन्ति गंगाधर मेहर विश्वविद्यालयस्य संस्कृत विभागस्य विभागीय प्रमुखाः, अपि च अस्माकं व्यासश्री परिवारस्य सक्रियाः सदस्याः भवन्ति। ताः अद्य बहु सम्यक् तत्र गंगाधर तत्र मेहर कृतिषु तत्र गवेषणधारा इति विषयम् उररीकृत्य सम्यक् आलोचितवत्यः। इति हेतोः तासां महोदयानां कृते व्यासस्य परिवारपक्षतः धन्यवादं कृतज्ञतां विनिवेदयामि। अत्र अस्माभिः सह बहवः शोधच्छात्राः गवेषकाः अपि संयोजिताः सन्ति। तत्र अस्माकं विदुष्यः श्री ललिता राणी महोदयाः सन्ति तिरुपतीयः, तत्र मञ्जुषा चन्ने महोदयाः सन्ति महाराष्ट्रीयः, पुनश्च अस्माकं कनिष्ठ भ्रातृकल्पः डाक्टर् जगमोहन आचार्य महोदयः झारखण्डतः अस्माभिः सह संयोजिताः सन्ति गतिकृष्ण पाणिग्राही महोदयः, केरलतः संयोजिताः सन्ति नम्बोदरी नारायण नम्बोदरी महोदयः, अस्माकं मातृकल्पः सावित्री सरस्वती महोदयाः अपि संयोजिताः सन्ति, अस्माकं शोधच्छात्रः सुब्रतः अपि विश्वनाथः अपि अत्र संयोजितः अस्ति, पुनश्च विवेकानन्द सेठी महोदयः अत्र संयोजिताः सन्ति। एभ्यः सर्वेभ्यः व्यासश्री परिवारपक्षतः हार्दं कृतज्ञताम् अपि च धन्यवादं वितनोमि। अपि च अस्माकं समन्वयकाः ये भवन्ति, भवन्तः सर्वे जानन्ति, ते छात्राणाम् उपकारार्थं नूतनं नूतनं विषयं नीत्वा आगच्छन्ति, तेषां कृते अपि व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। अपि च अस्माकं सभापतयः अस्माकं समेषां प्रातस्मरणीयः पूज्यः गुरवः आचार्यः हरकृष्णसत्पति महोदयः, तेषां कृते व्यासश्री परिवारपक्षतः साधुवादं कृतज्ञतां धन्यवादं च विनिवेदयामि। अपि च अद्य अस्माकं ये आसन् तत्र प्रस्तावना
स्वागत भाषणार्थम जे आसन अस्माकं गुरवः प्रमोदचंद्र मिश्र महोदयः कवि कोकिलः योगविदः साहित्यिकः प्रसिद्धः आलंकारिकः तेषामपि कृते अहम् यशस्वी परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। पुनश्च आगामिनि भानुवासरे अस्माकं कार्यक्रमः कः किं भविष्यति अस्मिन् विषये यदि काचित् सूचना अस्ति तर्हि अस्माकं समन्वयकः तत्र उपस्थापयिष्यन्ति। आचार्य अस्तु, आगामिनि भानुवासरे अपि विषयद्वयम् अस्माभिः स्थिरीकृतं यद् ब्रजसुन्दर मिश्र महोदयानां कृतिषु गवेषणाधारा, विवेकानन्द महोदयानां कृतिषु गवेषणाधारा, भक्तिद्वयं कस्य कस्या वा भागः भवति पश्यामः, तदनन्तरमेव पुनश्च गमिष्यामः उत्तरभारतं प्रति। इदानीं तु शान्तिपाठस्य कालः समागतः। अद्य तु पण्डा महोदयानां कन्यायाः रिङ्ग् सेरिमनि भवति, मग्दानम् सन्ति। गतिकृष्ण गतिकृष्ण अस्माकं वर्तते, गतिकृष्ण एव। आं महोदय, आम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ देहशान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वदेवाः शान्ति ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। विश्व कल्याणार्थम एव वयं तावत् शान्ति मन्त्रं प्रस्थापयामः। पुनश्च नवीन वर्षस्य कृते सर्वेभ्यः स्वागतम्। पुरातन वर्षस्य स्वर्णमयम् इतिहासं प्रति अपि धन्यवादार्पणं कुर्मः। आचार्य ललिताराणी महोदय, अस्तु इदानीं तु आदौ विश्वप्रार्थनं, तदनन्तरं वार्तालापं करिष्यामः। सर्वे सर्वेभ्यो नमो नमः।